अक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्म तत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिष्यतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्यं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशं हृदयं च प्यतोमुखम् अधोनिष्ट्यावितस्यान्तेनाभ्यामपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाविस्तुलं हत्याकोशसन्निभं तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोऽग्रमुग्विभजन् तिष्ठन् आहारमजरः कविः तीर्यक्रोधमदशायी रश्मयस्तस्य सन्तता सन्तापयति सन्देहमापादतमस्तकः तस्य मध्ये वह्निशिखाणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे वपास्वरः नीवारशोकवत्तन्वी पीता वा स्वस्तिनोपमा तस्य शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षरः परमस्वराट् ॐ तद्ब्रह्म ॐ तद्वायो ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्तं वषट्कारस्तं इन्द्रस्तं रुद्रस्तं विष्णस्तं ब्रह्मस्तं प्रजापतिः त्वं तदाप आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सुरो राजाधिराजाय प्रसख्य सायिने नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वैदां ब्रह्मणो वेदामृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च कीर्तिं प्रजां ददतु कर्पूर नीराजनं दर्शयामि नीराजनानन्तरं आचमनीयं समर्पयामि आचमनीयानन्तरं परिमलपत्रपुष्पाणि समर्पयामि